हरि ओम्। ऋषि श्रूयते वा? क्षम्यताम्, अत्र महती वृष्टिरस्ति इति कारणात् नेट्वर्क् समस्या आसीत्। मातृश्री आरभामहे। हरि ओम्। शक्यते। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। आरभ्यताम्। अस्तु, आरम्भं कुर्मः। ह्यः यदस्माभिः पठितं तत्र प्रश्नाः सन्ति वा? अस्तु, प्रश्नाः न सन्ति इति मत्वा अग्रे गच्छामि। ह्यः अस्माभिः किम् अवलोकितमिति चेत् वर्णानाम् उपदेशः कुतः कर्तव्यः इति चेत् तत्र अनुबन्धकरणार्थश्च एवं वृत्तिसमवायार्थः वर्णानाम् उपदेशः कर्तव्यः इति अस्माभिः पठितम्। अवगतं खलु सर्वेभ्यः? अस्तु, अवगतम् इति मत्वा अग्रे गच्छामि। तत्र इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः कर्तव्यः इति अस्माभिः पठितम्। इष्टबुद्धिः का नाम इष्टबुद्धिः इति चेत् तत्र इष्टान् वर्णान् भोत्स्यामहे इत्युक्तौ ये अभीप्सिताः वर्णाः येन उच्चारितेन यः साधुशब्दः अस्माभिः ज्ञातः भवति तादृश साधुशब्दज्ञानार्थं ये वर्णाः उपदेष्टव्याः, ये वर्णाः वक्तव्याः, ते वर्णाः एव अपेक्षिताः इत्यस्मात् वर्णानाम् उपदेशं कुर्मः इति उक्तमासीत्। तदेव उक्तम्, इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः, इष्टान् वर्णान् भोत्स्यामहे इति। न हि अनुपदिश्य वर्णानिष्टाः वर्णाः शक्याः विज्ञातुम् इत्युक्तौ उपदेशं विना इष्टाः वर्णाः ज्ञातुं न शक्यन्ते इत्यस्मात् इष्टान् वर्णान् जानीमहे इत्येतदर्थं वर्णानाम् उपदेशः कृतः इत्यर्थः। तदुपरि आक्षेपः कः इत्युक्तौ, यदि एवं वर्णानाम् उपदेशं कुर्मः तर्हि स्वरितादयः वर्णाः अपि प्रयोक्तुम् इष्टाः अस्माकं, परन्तु यदि केवलम् अस्माभिः के वर्णाः उपदिष्टाः इत्युक्तौ अ इ उ ऋ लिक् ऋ लृ ए ओ एते वर्णाः उपदिष्टाः। येषु वर्णेषु उदात्त अनुदात्त स्वरित ह्रस्व दीर्घ प्लुत इत्यादयः वर्णाः नैव वर्तन्ते इति कृत्वा तेषां साधुत्वं वा अथवा ते इष्टाः न स्युः खलु, परन्तु ते अपि वर्णाः शब्दोत्पत्तये सहकारं कुर्वन्ति इति कृत्वा तेषाम् अपि उपदेशः अपेक्षितः खलु। एवं तेषाम् अनुपदेशेन साधुत्वं तेषां कथम् अवगम्यते इति इदानीं प्रश्नः, आक्षेपः। सः तमेव आक्षेपं पठति भाष्यकारः। इष्टबुद्ध्यर्थश्च इति उदात्त अनुदात्त स्वरित अननुनासिक दीर्घप्लुतानाम् अपि उपदेशः, तेषाम् उपदेशः कर्तव्यः खलु इति वार्तिकस्य आशयः। इष्टबुद्ध्यर्थश्च इति चेत् यदि इष्टबुद्ध्यर्थं वर्णानाम् उपदेशः इति चेत् उदात्त अनुदात्त स्वरित अननुनासिक
अनुनासिक अननुनासिक दीर्घप्लुतानाम् अपि उपदेशः कर्तव्यः। एवं गुणाः अपि हि वर्णाः इष्यन्ते। एतादृशगुणयुक्ताः वर्णाः अपि अस्माभिः इष्यन्ते इति कृत्वा येषामपि वर्णानाम् उपदेशः कर्तव्यः खलु। इष्टबुद्ध्यर्थश्च वर्णानाम् उपदेशः इति चेत् इति आक्षेपम् इति प्रश्नः। एकश्रुत्या सूत्राणाम् इदानीम् अष्टाध्यायी सूत्राणाम् एकश्रुत्या अस्माभिः पाठः क्रियते इति कृत्वा तत्र उदात्तानुदात्त स्वरितयुक्ताः वर्णाः वर्तन्ते इति अष्टाध्यायी पाठः नावगम्यते। तस्मात् उदात्तानुदात्तादि सहितानपि वर्णान् सहितानामपि वर्णानां किम् उपदेशः कर्तव्यः खलु इति इदानीम् आक्षेपः। तदेव पठति एकश्रुत्या सूत्राणां पाठात् सर्वेषाम् उदात्तादीनाम् उपदेशः कर्तव्यः इत्याह इष्टबुद्ध्यर्थश्चेत् इति। अवगतं वा? आम् स्पष्टम्। हा, तदुत्तरं समाधानं प्रयच्छन्ति आकृत्युपदेशात् सिद्धम् इति। एवं उदात्तानुदात्तस्वरितयुक्ताः वर्णाः इष्टाश्चेदपि तेषाम् उपदेशः पृथक्त्वेन कर्तव्यः इति नास्ति। तत्तु कथं सिद्ध्यति इत्युक्तौ आकृत्युपदेशादेव सिद्ध्यति इत्यर्थः। कः नाम आकृत्युपदेशः इति चेत् जातिपक्षः अत्र उच्यते। आकृत्युपदेशात् सिद्धमित्यनेन जातिपक्षः उच्यमानः। एकः अकारः उक्तः चेत् अकारः अकारम् अत्वेन वयं गृह्णीमः इत्यस्मात् यत्र यत्र अकारम् अत्वम् इति जातिः वर्तते अत्वजातियुक्ताः सर्वेपि वर्णाः गृहीताः भवन्ति इत्यस्मात् सर्वेषामपि उदात्तानुदात्तस्वरित भेदयुक्ताः एवं ह्रस्वदीर्घप्लुतभेदयुक्ताः अनुनासिक अननुनासिक भेदयुक्ताः सर्वेपि वर्णाः गृहीताः भवन्ति आकृत्युपदेशात् इति कृत्वा पुनः पृथक्त्वेन उपदेशः तेषाम् अपेक्षितः इति नास्ति इत्यर्थः। तदेव उक्तम् आकृत्युपदेशात् सिद्धम् इति। यदा आक्षेपः कृतः तत्र वर्णानाम् उपदेशकाले अ इ उन् इत्यादयः वर्णाः एव उपदिष्टाः। तत्र तद्भेदयुक्ताः इत्युक्तौ अकारभेदयुक्ताः वर्णाः नोपदिष्टाः इत्यस्मात् पुनः तेषाम् उपदेशः ते अपि वर्णाः इष्टाः इत्यस्मात् तेषामपि उपदेशः कर्तव्यः वा इति चेत् तत्प्रति उत्तरं दीयते आकृत्युपदेशात् सिद्धम् इति। अवर्णाकृतिरुपदिष्टा सर्वम् अवर्णकुलं गृह्णाति तथा इवर्णाकृतिः तथा उवर्णाकृतिः। एवं प्रत्येकं वर्णस्यापि आकृतिः अत्र गृहीतः भवति इत्यस्मात् आकृतिग्रहणात् सर्वेषामपि भेदानां ग्रहणं भवति इत्यस्मात् पुनः पृथक्त्वेन उपदेशः कर्तव्यः इति नास्ति इति भाष्यकाराणाम् आशयः। तत्र प्रदीपः आकृत्युपदेशादिति उपात्ते अपि विशेषः नान्तरीयकत्वात् जातिप्राधान्यविवक्षायां न विवक्ष्यते इत्यर्थः। इत्युक्तौ जातिप्रधानविवक्षायां पृथगुपदेशः न विवक्षितः इत्यर्थः। स्पष्टं वा? अवगतम्? उपात्तः अपि नाम उपात्तः इत्युक्तौ निर्दिष्टः इत्यर्थः, उक्तः इत्यर्थः। विशेषः उपात्तः चेदपि नान्तरीयकतया इत्युक्तौ तद्गतभेदाः अपि गृहीताः भवन्ति इत्यर्थः। स्पष्टं वा? स्पष्टम्। इदानीं तदुपरि पुनः अग्रे आक्षेपः क्रियते। अस्तु, भवद्भिः किम् उक्तम्? आकृत्युपदेशात् सर्वेषामपि वर्णानां किं भवति? ज्ञानं भवति इति भवद्भिरुक्तं खलु। यद्येवमुच्यते
तर्हि कलादिदोषाः संवृतादयः दोषाः दोषसहिताः ये वर्णाः तेष्वपि वर्णेषु अत्वजातिः उत्वजातिः इत्वजातिः वर्तते इति कृत्वा आकृत्युपदेशाद् यथा भेद इत्युक्तौ उदात्तानुदात्तभेदयुक्ताः वर्णाः गृहीताः भवन्ति तद्वत् कलादिदोषसहिताः अपि वर्णाः गृहीताः भवन्ति खलु। यदि कलादिदोषसहिताः अपि वर्णाः गृहीताः भवन्ति तर्हि इष्टान् वर्णान् भोत्स्यामहे इति कथं सिद्धं भवति। अनिष्टाः अपि ये वर्णाः तेषामपि वर्णानाम् उपदेशः कृतः इति स्यात् खलु। अयं च दोषः खलु इति इदानीं भाष्यकाराणाम् आक्षेपः। आकृत्युपदेशात् सिद्धम् इति चेत् संवृतादीनां प्रतिषेधः वक्तव्यः स्यात्। इत्युक्तौ ये दोषसहिताः वर्णाः दुष्टाः वर्णाः ते अपि गृहीताः भवन्ति इति कृत्वा तेषां वर्णानां पुनः किं वक्तव्यं स्यात्, प्रतिषेधः वक्तव्यः स्यात् खलु इति इदानीम् आक्षेपः। अवगतो वा आक्षेपः? आम् स्पष्टम्। आकृत्युपदेशात् सिद्धमिति चेत् संवृतादीनां प्रतिषेधः वक्तव्यः। अत्र संवृतः इत्यनेन संवृतः विवृतः इति यः अकारस्य भेदः सः अत्र न गृह्यमाणः। संवृतः इति दोषः। के पुनः संवृतादयः दोषाः के इति चेत् संवृतः, कलः, ध्मातः, एणीकृतः, अम्बूकृतः, अर्धकः, ग्रस्तः, निरस्तः, प्रगीतः, उपगीतः, क्षिण्णः, रोमशः इति संवृतादयः दोषाः इति केचन वदन्ति। अपरे केचन संवृतादयः दोषाः के इति चेत् ग्रस्तं, निरस्तम्, अवलम्बितं, निर्हतम्, अम्बूकृतं, ध्मातमथो विकम्बितम्, अपि च संदष्टम्, एणीकृतम्, अर्धकं, द्रुतं, विकीर्णम् एताः स्वरदोष भावनाः इति अन्ये केचन वदन्ति। अतो एतदग्रे इतोपि अन्ये किं वदन्ति, व्यञ्जनादयः दोषाः इति वदन्ति। तर्हि एतेषां दोषाणाम् अर्थः कः इति चेत् तत्र कलह इत्यस्य कः अर्थः, संवृतः इत्यस्य कः अर्थः इत्युक्तौ अकारादीनां संवृतत्वमिति कश्चन दोषः वर्तते। कः दोषः? यः वयम् अकारस्य संवृतः विवृतः इति भेदं पठामः खलु, सः संवृतः अकारः इति यः वदामः सः संवृतः दोषः न। तर्हि कः इति चेत् सन्ध्यक्षरेषु विवृतः अकारः इदानीम् अकारस्य विवृतत्वमिति एकः भेदः वर्तते। भेदवान् अकारः इदानीम् अस्माभिः उच्चारणीयः, परन्तु तत्काले विवृततमः अकारः उच्चार्यते। विवृते अकारे उच्चारणीये विवृततमः अकारः उच्चार्यते चेत् सः संवृतः दोषः इत्युच्यते। अवगतं वा? संवृतदोषवान् अकारः सः इत्युच्यते। तादृशः अकारः दुष्टः अकारः, तत्रापि किं वर्तते, अत्वजातिः वर्तते इति कृत्वा आकृत्युपदेशात् सिद्धम् इत्युच्यते चेत् तस्यापि संवृतदोषयुक्त अकारस्यापि ग्रहणं स्यात् इति दोषः। स्पष्टं वा? तत्र केवलं विवृतस्य स्थाने विवृततमस्य उच्चारणम्। न एवं विवृते अकारे उच्चारणीये विवृततमः उच्चार्यते, सः दोषः। तत्तु दोषः, सः एव दोषः संवृतः दोषः इति उच्यते। सत्यं। विवृतस्य स्थाने विवृततमस्य उच्चारणं भवति, अन्ये भेदानाम् उच्चारणं न भवति वा?
अन्येषां भेदानाम् उच्चारणं न भवति। इदानीं पश्यन्तु महोदय, अकारः स्वरितः अकारः मया उच्चारणीयः चेत् अ इति स्वरितवान् यः अकारः तस्यैव स्वरितभेदवान् सः अकारः, तत्र अन्ये भेदाः न भवन्ति। एवं विवृतः अकारः केवलः मया उच्चारणीयः, तत्र इदानीं सम्यक् अस्माभिः वेदेषु ज्ञातुं शक्यते तत्र कीदृशभेदवान् अकारः उच्चारणीयः इत्युच्यते सः एव उच्चारणीयः, तदन्यः उच्चार्यते चेत् सः तत्र दुष्टः खलु। इदानीं सानुनासिकनिरनुनासिकभेदेषु वयं सम्यक् स्पष्टं ज्ञातुं शक्नुमः। सानुनासिकः अकारः उच्चारणीयः चेत् अ इत्येव उच्चारणीयम्, यदि तत् स्थाने अ इति उच्चार्यते चेत् सः निरनुनासिकः, तर्हि सानुनासिकस्थले निरनुनासिकः उच्चार्यते चेत् सः दोषः खलु। एवं प्रकृतेऽपि विवृतः अकारः उच्चारणीयः, किञ्चित् विवृततमः उच्चार्यते चेत् सः दोषः इति। अवगतं वा? स्पष्टम्। हा, इदानीं कलह नाम कः दोषः? कलदोषः इत्युक्तौ कः इति चेत् स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः इति। इदानीम् अकारः कण्ठे उच्चारणीयः, सः एव अकारः कण्ठान् नोच्चार्यते, स्थानान्तरे उच्चार्यते चेत् सः दुष्टः अकारः इत्यर्थः। तस्य दोषस्य कलह दोषः, कलदोषयुक्तः अकारः इत्युच्यते। अवगतम्? स्वरः स्थानान्तरे अपि उत्पादयितुं एवम् अवश्यं स्थानान्तरे अपि उच्चारयितुं शक्याः। यदि स्थानान्तरे उच्चार्यन्ते तर्हि सः दुष्टः वर्णः इत्यर्थः। स्पष्टम्? अग्रे ध्मातः इति, ध्मातः इति दोषः। ध्मातदोषः कः इति चेत् श्वासभूयिष्ठतया ह्रस्वेऽपि दीर्घ इव लक्ष्यते इति। इत्युक्तौ श्वासस्य निग्रहः वर्णोच्चारणकाले अस्मभ्यं भवेत्। इदानीं ह्रस्वः अकारः उच्चारणीयः इति अस्माभिः इष्यते, परन्तु ह्रस्ववर्ण उच्चारणकाले किञ्चित् श्वासः दीर्घः श्वासस्य आधिक्यं भवति चेत् तत्र दीर्घः वर्णः उच्चारितः भवति अस्माभिः। दीर्घः वर्णः उच्चारितः भवति चेत् सः ह्रस्वः न भवति इति कृत्वा सः ध्मातः इति उच्यते। श्वासभूयिष्ठतया ह्रस्वे उच्चारणीये अपि सः वर्णः दीर्घ इव लक्ष्यते अस्माभिः, इत्युक्तौ दीर्घवद् उच्चार्यते, सः दोषः ध्मातः इत्युच्यते। ज्ञातं वा? एवं एणीकृतः इति। एणीकृतः इत्युक्तौ अविशिष्टः किमयम् ओकारः अथवा औकारः इति सन्देहः भवति। इत्युक्तौ अस्माभिः औकारः उच्चारणीयः, वस्तुतः ओकारः उच्चारणीयः। ओकारः उच्चार्यते चेत् यः श्रोता सः अनेन ओकारः उच्चारितो वा अथ औकारः इति श्रोतुः सन्देहः स्यात्। यः श्रोता तस्मै सन्देहः भवति, तादृशः ओकारः सन्देहसहितः ओकारः उच्चार्यते चेदस्माभिः सः ओकारः एणीकृतः इत्युच्यते। एणीकृतदोषसहितः ओकारः अस्माभिः उच्चारितः इति। तस्मात् औकारवत् श्रोतुः ज्ञानं भवति चेत् अस्माकम् ओकारे सः अस्माभिः उच्चारितः ओकारः एणीकृतदोषसहितः इति। तस्मात् तादृशः दोषयुक्तः वर्णः न उच्चारणीयः इत्यर्थः। एवम् अम्बूकृतः इति, यः व्यक्तः अपि अन्तर्मुखमिव श्रूयते। वर्णः अस्माभिः उच्चारितः, उच्चारिते वर्णे सः किं लोके अस्माभिः प्रयुज्यते खलु, किं कण्ठे एव वदति स्पष्टम् उच्चारयतु इति।
तादृशः वर्णः, तेन वर्णः उच्चारितः परन्तु सः स्पष्टं न श्रूयते, तादृशः अस्पष्टः वर्णः उच्चार्यते चेत् सः अम्बूकृतः इत्युच्यते। इत्युक्तौ गिलनं क्रियते खलु वर्णस्य, सः अम्बूकृतदोषयुक्तः वर्णः इति। एवम् अर्धकः इति, अर्धकः इत्युक्तौ दीर्घः तत्र अस्माभिः उच्चारणीयः, दीर्घे उच्चारणीये अपि ह्रस्व इव सः दीर्घः श्रूयते चेत् सः अर्धकः इत्युच्यते। एवं ग्रस्तः इति, ग्रस्तः इत्युक्तौ जिह्वामूले वर्णः उच्चारणीयः, सः तत्रैव तिष्ठति, तत अग्रे इत्युक्तौ स्पष्टं न श्रूयते, सः ग्रस्तः इत्युच्यते। निरस्तः इति, निरस्तः इत्युक्तौ निष्ठुरः इति, यः वर्णः यथा प्रयोक्तव्यः तथा न प्रयुक्तः। इदानीं महाप्राणे उच्चारणीय अधिकः महाप्राणः उच्चार्यते, सः निष्ठुरः इत्युच्यते। एवं प्रगीतः, प्रगीतः इत्युक्तौ वर्णः समवायवत् गानवद् उच्चार्यते चेत् सोऽपि दोषः, दुष्टः वर्णः इत्युच्यते। एवं उपगीतः, उपगीतः इत्युक्तौ समीपवर्णान्तर गीत्या अनुरक्तः इति। यः वर्णः उपदिष्टः तत् समीपवर्णेन साकं इत्युक्तौ तत् समीपवर्णस्य वर्णः गानवद् उच्चार्यते चेत् तदुत्तरम् उच्चारितः वर्णः स्पष्टं न श्रूयते, सः उपगीतदोषयुक्तः इत्युच्यते। क्षिण्णः इति, वर्णः कम्पमानः अस्माभिः उच्चार्यते चेत् सः क्षिण्णदोषयुक्तः इत्यर्थः। रोमशः, गम्भीरः, अत्यन्तं गम्भीरः, वस्तुतः तत्र गाम्भीर्यं नापेक्षितं, तादृशस्थाने गम्भीरः वर्णः उच्चार्यते चेत् सः रोमशः इति दोषः। एवम् अवलम्बितः, वर्णान्तरसम्भिन्नः इत्युक्तौ वर्णान्तरम् अवलम्ब्य अस्माभिः अन्यः वर्णः उच्चार्यते चेत् सः अवलम्बितदोषः, दोषयुक्तः इत्यर्थः। निर्हतः इत्युक्तौ रूक्षः इत्यर्थः, अत्यन्तं क्लिष्टः वर्णः उच्चार्यते चेत् सः निर्हतः दोषः इत्युच्यते। सन्दष्टः इत्युक्तौ वर्धितः इव, वर्धित इव वर्णः उच्चार्यते चेत् सः सन्दष्टः इति दोषः, सन्दष्टदोषसहितः वर्णः इति। विकीर्णः इति, वर्णान्तरे प्रसृतः, अस्माभिः यः वर्णः उच्चार्यते सः वर्णान्तरेपि वर्णान्तरमिव श्रूयते चेत् सः प्रसृतः दोषः इति। एवम् एतादृशदोषसहिताः अपि वर्णाः सन्ति इति कृत्वा यदि आकृत्युपदेशात् सर्वेषां ग्रहणं भवति इत्युच्यते, तर्हि एवं दोषसहितानामपि वर्णानां किं स्यात्, ज्ञानं स्यात् इत्यस्मात् किं न वक्तव्यम्, आकृत्युपदेशात् समीचीनानां वर्णानां प्रतिपत्तिः भवति इति न वक्तव्यम् इत्यर्थः। स्पष्टं वा? आम्, स्पष्टं। तत्र एकः सन्देहः, तत्र एणीकृतः इति यः दोषः, तत्र ओकारस्य उच्चार्यमाणे श्रोतुः पक्षे तत् ओकार वा औकार वा तयोः मध्ये सन्देहः जायते चेत् सः दोषः एणीकृतः इति उच्यते। सम्यक् सम्यक्। तत्र किम् ओकार औकार उभयो दीर्घवर्णौ, दीर्घवर्णौ चेदपि ओकारः भिन्नः औकारः भिन्नः खलु। ओकारे ओत्वं वर्तते, औकारे औत्वं वर्तते। औत्वं वर्तते। तर्हि एणीकृतः यः दोषः सः केवलम् ओकार औकार विषये वा एकार ऐकार विषये अपि एणीकृतदोषः वक्तुं शक्यते? सर्वेषां वर्णानां विषये अपि वक्तुं शक्यते। अत्र उदाहरणत्वेन प्रदर्शितं तावदेव। सर्वेषामपि वर्णानाम्, इदानीं मया अकारः उच्चारणीयः, अकारम् उच्चारयन्ती अस्मि इत्युक्त्वा आ इति वदामि चेत् अयम् एणीकृतः दोषः, यतः मया अभीप्सितः अकारः वक्तुम्। इदानीं रमा इति मया शब्दप्रयोगः कर्तव्यः, रमा इति काचित् बालिका, सा मया आह्वातव्या, अस्तु। तदा मया राम इति आहूयते चेत् तत्र अकारे उच्चारणीये मया आकारः उच्चारितः, अयं भवद्भिः आकार इति गृहीतः मम अकारः, अतः अत्र एणीकृतः दोषः वर्तते।
अवगतं वा? आम् स्पष्टम्। हम्म। एवं दोषसहिताः वर्णाः अपि गृहीताः स्युः, अतः आकृत्युपदेशात् सिद्धमिति न वक्तव्यम् इति आक्षेपः। एकवारं पठामि। आकृत्युपदेशात् सिद्धम् इति चेत् संवृतादीनां प्रतिषेधः वक्तव्यः। के पुनः संवृतादयः? संवृतः, कलः, ध्मातः, एणीकृतः, अम्बूकृतः, अर्धकः, ग्रस्तः, निरस्तः, प्रगीतः, उपगीतः, क्षिण्णः, रोमशः इति। अपर आह ग्रस्तं, निरस्तमविलम्बितं, निर्हतं, अम्बूकृतं, ध्मातमथः विकम्पितम्, संदष्टमेणीकृतम्, अर्धकं, द्रुतं, विकीर्णमेताः स्वरदोषभावनाः इति। अतः अन्ये व्यञ्जनदोषाः। तत्र प्रदीपः संवृतादीनाम् इति। अकारादीनां संवृतत्वं न दोषः, न तु अकारस्य संवृतत्वं दोषः, न तु अकारस्य संवृतगुणत्वात्। इत्युक्तौ अकारस्य संवृतगुणत्वात् दोषः न, तर्हि संवृतः इति भिन्नः एव दोषः। सः कः दोषः इति चेत् तत्र सन्ध्यक्षरेषु विवृततम उच्चार्येषु संवृतत्वं दोषः। कलः स्थानान्तरनिष्पन्नः काकलिकत्वेन प्रसिद्धः। अहं पठन्ती गच्छामि, यदि न स्पष्टं तर्हि पृच्छन्तु महोदय। ध्मातः श्वासभूयिष्ठतया ह्रस्वेऽपि दीर्घ इव लक्ष्यते। एणीकृतः अविशिष्टः किमयम् ओकारः अथ औकारः इति यत्र सन्देहः। अम्बूकृतः यः व्यक्तः अपि अन्तर्मुखमिव श्रूयते। अर्धकः दीर्घेऽपि ह्रस्वः इव। ग्रस्तः जिह्वामूले निगृहीतः, अव्यक्त इत्यपरे। निरस्तः निष्ठुरः। प्रगीतः सामवदुच्चारितः। उपगीतः समीपवर्णान्तरगीत्या अनुरक्तः। क्षिण्णः कम्पमान इव। रोमशः गम्भीरः, अविलम्बितः, वर्णान्तरसम्भिन्नः, निर्हतः, रूक्षः, सन्दष्टः, वर्धित इव। विकीर्णः वर्णान्तरे प्रसृतः। एकोऽपि अनेकनिर्भासीत्यपरे। स्वरदोषभावनाः इति। स्वरदोषगोत्राणि अनन्ताः हि दोषाः अशक्तिप्रमादकृताः। इत्युक्तौ असामर्थ्यात् वर्णे अनेके दोषाः कर्तुं शक्यन्ते, तेषामपि ग्रहणं स्यात्। तस्मात् आकृत्युपदेशात् सिद्धम् इति न वक्तव्यम् इत्युक्तम्। स्पष्टं वा? अस्तु, तर्हि अत्र अद्य समापयामः। अयं न दोषः इति अग्रे भाष्यकाराः साधयन्ति, तत् श्वः पश्यामः। अस्तु, अत्र समापयामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि।